श्रीकृष्णस्तोत्रम् श्रीगणेशाय नमः। इन्द्र उवाच, अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयमनन्तजं भक्तध्यानाय सेवायै नानारूपधरं वरम् शुक्लरक्तपीतश्यामं युगानुक्रमणेन च शुक्लतेजःस्वरूपं च सत्ये सत्यस्वरूपिणं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्म तेजसा द्वापरे पीतवर्णं च शोभितं पीतवाससा कृष्णवर्णं कलौ कृष्णं परिपूर्णतमं प्रभुं नवधाराधरुत्कृष्ट श्यामसुन्दर विग्रहं नन्दैकनन्दनं वन्दे यशोदानन्दनं प्रभुं गोपिकाचेतनहरं राधाप्राणाधिकं परं विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च रूपेण प्रतिमेनैव रत्नभूषणभूषितं कन्दर्पकोटिसौन्दर्यं विभ्रतं शान्तमीश्वरं क्रीडन्तं राधया सार्धं वृन्दारण्ये च कुत्रचित् कृत्रचिन्निर्जनेरण्ये राधावक्षस्थलस्थितं जलक्रीडां प्रकुर्वन्तं राधया सह कुत्रचित् राधिकाकबरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचिद्राधिकापादे दत्तवन्तं लक्तकं राधार्चवितताम्बूलं गृह्णन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिद्राधां पश्यन्तीं वक्रचक्षुषा दत्तवन्तं च राधायै कृत्वा मालं च कुत्रचित् कुत्रचिद्राधया सार्धं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धृतवन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विहरन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं तां विहाय च कुत्रचित् विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवां गणं व्याहरन्तं कुत्रचिद् बालकैः सह कालीयमूर्ध्निपादाब्जं दत्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचिद् बालकैः सह स्तुत्वा शक्रस्तवेन्द्रेण प्रणनाम हरिं भिया पुरा दत्तेन गुरुणा रणे वृत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत्कुमाराय
पुष्करे ब्रह्मणा पुरा तेन चांगिरसे दत्तं गुरवेंगिरसा मुने इदमिंद्र कृतं स्तोत्रं नित्यं भक्त्या च यः पठेत इह प्राप्य दृढ़ां भक्तिमन्ते दास्यं लभे ध्रुवं जन्म मृत्यु जरा व्याधि शोकेभ्यो मुच्यते नरः नहि पश्यति स्वप्नेपि यमदूतं यमालयम् श्री ब्रह्म वैवर्ते इन्द्रकृतं श्रीकृष्णस्तोत्रं सम्पूर्णम् ॐ नमो भगवते वासुदेवाय।